श्रीमद्भागवतं चतुर्थस्कन्धः अध शब्दमोऽध्यायः 36 श्लोकम्। त्वामृते अधीशनाङ्गैर्मखशोभते शेषकीन कबन्तो यदा पूरुषः लोका बालावूचुगो दृष्ट किं नो दृक्पिरसत् ग्रहैस्त्वं प्रत्यक्दृष्टा दृश्यते येन दृश्यं माया हेषा भवदीया हि भूमन् यस्त्वं चष्टपञ्चभिर्भाषिभूतैः योगेश्वरावूचुगो प्रेयाणते अन्यो अस्त्य मुदस्त्वयि प्रभो विश्वात्मनिक्षेण पृथक्य आत्मनः अदाभिभक्त्ये सदयो बदाबताम् अनन्यवृद्ध्य अनुग्रहाण वत्सल जगदोद्भवस्थितिलयेषु दैवतो बहुविद्यमानगुणया आत्ममायया रचितात्मभेदमदये स्वसंस्थया विनिर्वर्तित ब्रह्मगुणात्मने नमः। ब्रह्म उवाच नमस्ते श्रितसत्त्वाय धर्मादीनां च शूतये निर्गुणाय च यत्काष्ठां नागं वेद अपरे अपि च। अग्निरुवाच यत्तेजसागं शुषमिद्दतेजा हव्यं वगे स्वद्र आज्यसिक्तं तयज्ञियं पञ्चविधं पञ्चभिगे स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञं देवावूचुः पुरा कल्पाभाये स्वकृतमुदरीकृत्य विकृतं तवेमात्मा अस्तस्मिन् सलिल उर केन्द्रादिशयने गुमान् शेषे सिद्धैके कृते विंसृजित अध्यात्मपदविके स एवात्याक्ष्णोर्यः पदिचरसि प्रत्यान् अवशिनः गन्धर्वावूचुको अंशांशास्ते देवमरीचि आतये येते ब्रह्मेन्द्राद्या देवगणा रुद्रपुरोकाः क्रीटापाण्डं विश्वमिदं यस्य विभूमन् तस्मै नित्यं नादनमस्ते करवाम। विद्याधरावूचुको त्वन्मायया तम् अभिवद्य कलेवरेऽस्मिन् कृत्वा ममागमिति दुर्मतेरुद्वतैः स्वैः क्षिप्तो अभ्यसद्विषयालालस आत्ममोहं युष्मत्कथामृतनिषेवकभूद्भियुस्तस्येद् ब्राह्मणावूचुको कं त्रस्त्वं कविस्त्वं हुताश स्वयं त्वं कीमन्त्रक शमित्तु दर्भभाद्राणि च तं सदस्यात्विजेदम्बति देवता अग्निहोत्रं स्वता सोम आज्यं पशुभो त्वं पुरा काम्रसाया महाशूकरो दंश्चया पद्मिनीं वारणेन्द्रो यथा स्तूयमानो नदन् लीलया योगभेद्युज्जगर्त त्रयीकात्रयज्ञकृतुको स प्रसीद त्वं समाम मागमा कौक्षतां दर्शनं ते परिपृष्ट सत्कर्मणां कीर्त्यमाने नृभिर्नाम्नि यज्ञेशते यज्ञविघ्नाक्षयं यान्ति तस्मै नमः। मैत्रेयोवाच इति दक्ष कविर्यज्ञं भद्ररुद्रावमर्शितं कीर्त्यमाने ऋषिकेशे सन्निन्ये यज्ञभावने भगवान् स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं बभाष आभाष प्रीयमान इवानक। श्री भगवान् वाच अहं ब्रह्मा च सर्वच्च जगतः कारणं परम् आत्मेश्वर उपतृष्टा स्वयं त्रिकविशेषणः आत्ममायां समाविश्य सोऽहं गुणमयीं द्विज सुजन् रक्षन् हरन् विश्वं तत्रे सद्यान्तर्योचिता तस्मिन् ब्रह्मन् यद्विदीये केवले परमात्मनि ब्रह्मरुद्रौ च भूतानि वेदेनाज्ञो अनुपश्यति यदा भुमानस्वाङ्गेषु शिरभान्यादिषु क्वचित् पारक्य बुद्धिं कुरुते एवं भूतेषु मत्परः त्रयाणाम् एकभावानां यो न पश्यति वै पिता सर्वभूतात्मनां ब्रह्मण् ससान्तिमधिगच्छति। मैत्रेयोवाच एवं भगवता आदिष्ट प्रजापतिर्बधिर्गरिम् अर्चित्वा क्रतुना स्वेन देवा अनुभयतो अयजत् रुद्रं तस्मेन भागेन युवादवासमाहितः कर्मणोदवा वाशनेन सोमपानीधरानपि उदवस्य सकर्तृभिके शस्नाव नाभवभृतं ततः तस्मा अभ्यनुभावेन स्वेनैवावाप्यधरादशे धर्म एव मतिं तत्त्वा धृतदाशास्तेति वं ययुगो एवं दाक्षायणी कृत्वा शती